अथ श्री गजेन्द्र मोक्ष स्तोत्रम श्री गणेशाय नमः। श्री शुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोरिधि जजाप परमं जाप्यं प्राज्ञर्मन्युशिक्षितं। गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादि बीजाय परेशाय धीमहि यस्मिन्निदं यतश्चेदं येनेदं ये इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयं भुवम्। यः स्वात्मनीदं निजमायार्पितं क्वचिद् विभातं क्वच तत्तिरोहितम् अवित्रिकसाक्षुभयं तदीक्षति स आत्ममूलोऽवतु मां परात्परः। कालेन पञ्चमित्तेषु कृष्णसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारे विराजते विभुः। न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा न कस्याकृतिभिर्विचेष्टतो दुरन्त्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्ति लोकव्रतमव्रणं वने भूतात्मभूतः सुहृदः स मे गतिः। न विद्यते यस्य च जन्म कर्म वा न नामरूपी गुणदोष एव वा तथापि लोकाप्ययसम्भवाययः स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणे नन्दशाक्तये अरूपायोरुरूपाय नमः आचार्यकर्मणे। नमः आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्क्रम्येण विपश्चित। नमः कैवल्यनाथाय निर्वाणसुखसंविदे। नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च। क्षेत्रज्ञाय नमस्तुभ्यं सर्वाजक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणदृष्टि सर्वप्रत्यय हेतवे असताच्छाय योक्ताय सदा भासाय ते नमः। नमो नमस्ते खिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणे छन्न चिदोष्मपाय तक्षोपविस्फोर्जितमानसाय नैष्कर्म्यभावेन विवार्जितागम स्वयं प्रकाशाय नमस्करोमि। मातृप्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसीन सर्वतनुभृन्मनसि प्रतीत प्रत्यग्दृशि भगवति प्रिहति नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु साक्तैर्दुष्प्रापणाय गुणसङ्गविवार्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवति नम ईश्वराय। यं धर्मकामार्थविमोक्तिकाम भजन्त इष्टां गतिमाप्नुवन्ति किं त्वा शिशोरात्यपि देहमाव्ययम् करोतु मेदप्रदयो विमोक्षणम्। एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नाः। तमक्षरं ब्रह्म परं परेश माव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फलव्या च कलया कृताः। यथार्चिशोग्नेः सवितुर्गभस्तयो निर्यान्ति संयान्ति सकृत्स्वरोचिसाः तथा यतोऽयं गुणसम्प्रभावो बुद्धिर्मनः कानि शरीरसर्गाः। स वै न देवासुरमर्त्यतिर्यं न स्त्री न सण्डो न पुमान्न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेदशेषो जयतादशेषः। जिजीविसीनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन नयस्य विप्लवस् तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नतोऽस्यहं। नमो नमस्तुभ्यमसह्य वेग शक्तित्रयाय अखिलधीगुणाय प्रपन्नपालाय दुरन्तशाक्तये
kadindriyana manavapya vartmani nayam veda sumatmanam yachaktya handhiya hatam tam durateya mahatmyam bhagavanta mitosyaham sri shuka uvacho evam gajendra mupaparnita nirvishesam brahmadayo vivida linga vidabhimanah naite yadopasa sripur nikhilatmakatvat yatra khila maramayo harira virasit tam tadvadayartam upalabhya jagannivasah stotram nishamya divijaihi sahasanstuvadbhi chando mayena garudena samuyyamanas chakra yudobhyagamadasu yato gajendra santasarashyurubalena grihita artu drishtva garotmati harim kha upata chakram utchipya sambhujakaram girmaha kritsran narayana khila guru bhagavan namaste tam viksha pidita majah sasavatirya sagrahamashu sarasah kripayojjahara grahad vipatita mukha darina gajendram sampashyatam harinamo mochodostriyanam iti srimad bhagavate mahapurane sangitayam ashtam skandhi sri gajendra mokshanam nama tritiyodhyayah